नमः महोदय, मम नाम धर्मिष्ठा अस्ति। अहम् अष्टमया कक्षायां छात्रा अस्मि। मम विषयः सिंहस्य च मूषकः कथाम् अस्ति। अस्मिन् मॉडल द्वारा एकः कथां प्रस्तुत करोमि। एकदा वनमध्ये एकस्य सिंहस्य निन्दा कृतवानः। तदा एकः मूषकः क्रीडन् क्रीडन् सिंहस्य शरीरम् आरोहतः। सिंहस्य जागृतः जातः स अतीव क्रोधः। स गृहीत्वा मारयितुम् आरब्धवान्। मूषकः अवदत्, मामक्ष्यम्, अहं त्वं साहाय्यं करिष्यामि। किन्तु सिंहस्य हसितवान् और मूषकः मुमोच। केषाञ्चित् दिवसानन्तरे सिंहस्य जालेवत् अभवत्। ता दृष्ट्वा एवं मूषकः आगत्य जालं कृत्वा चितवानः। सिंहस्य मुक्तः अभवत्। सिंहस्य अवदत्, धन्यवादः मित्रो, उभौ उत्तमौ मित्रो अभवताम्। धन्यवादः।